अथ यजमान भाले तिलकं कुर्यात् श्रीवासुदेव विमलामृतधाम वासं नारायणं नरकतारणनामधेयं श्यामं सितं द्विभुजमेव चतुर्भुजं च त्वं भक्तिधर्मतनयं शरणं प्रपद्ये। मंत्रार्था सफला सन्तु पूर्णा सन्तु मनोरथा शत्रुणां बुद्धिनाशोस्तु मित्राणामुदयस्तव। हाथમાં ફૂલ ને ચોખા રાખવા, ભગવાનનું ધ્યાન ધરવું। વાણી મંગલ રૂપિણી ચ હસિતમ યસ્યાસ્તિ વૈ મંગલમ નેત્રે મંગલ દે ચ દુર્વિલસિતમ નૃણાં પરમ મંગલમ વક્त्रं મંગલ કૃચ્ચ પાદ ચલિતમ યસ્યાખિલમ મંગલમ સોયમ મંગલ મૂર્તિરાશુ જગતો નિત્યમ ક્રિયાન મંગલમ। ભગવાનને વધાવી દેવા। અત શિખા બંધનમ મસ્તક ઉપર હાથ મૂકી રાખવો। શ્રીધર શ્રીપતે સ્વામીન ભક્તા નામ ભયંકર ઇષ્ટદેવ શિખા બંધે સ્વામિનારાયણ પ્રભો। હાથ ધોઈ નાખવાના ડીશમાં। अथ यज्ञोपवीतम हाथ जोड़ी राखवा। हरि ओम तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतं प्रब्रवाम शरदः शतं अदीनास्यामः शरदः शतं भूयश्च शरदः शतात्। यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यस्सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। 3 વખત આચમન કરી જવું। ओम श्री नारायणाय नमः, ओम श्री वासुदेवाय नमः, ओम श्री विष्णवे नमः। हाथ धोई नाखवाना। 3 વખત प्राणायाम કરી જવા। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। अत शांति पाठ। हाथमा फूल ने चोखा राखवा। समग्र विश्वना तमाम जीव प्राणी मात्रना अंतरमा शांति थाय। स्थावर जंगम पशु पक्षी पृथ्वी सौना हृदय में शांति थाय एना माटे आपणे शांति पाठ करिए। ओम द्यौः शांतिरंतरिक्ष गुम शांति पृथिवी शांतिरापः शांतिरोषधयः शांतिः वनस्पतयः शांतिर्विश्वे देवाः शांतिर्ब्रह्म शांतिः सर्वगुम शांतिः शांतिरेव शांतिः सामा शांतिरेधि। या पृथिव्यां च या स्वर्गे स्थिता चैवान्तरिक्षके जले स्थले च या शांति सास्तु शांतिस्तवान्तिके। अभयं देहि मे स्वामिन् तव भक्तिं च यच्छ मे सम्नः कुरु प्रजाभ्यो मे पशुभ्य शं कुरु प्रभो। ह्रीं शांतिः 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 सुशांतिर्भवतु सर्वारिष्ट सर्वोपद्रव शांतिर्भवतु। अत संकल्पः। आचमनीमां जळ लई राखवुं। चोखाना 2 દાણા મૂકવા। महापूजानो आपणे संकल्प करीए छीए। ओम श्री विष्णुरविष्णुरविष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणो द्वितीये परार्धे श्री श्वेतवाराह कल्पे सप्तमवैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे भूर्लोके जम्बूद्वीपे भारतवर्षे आर्यावर्तांतर्गत ब्रह्मावर्तैकदेशे गुजरात प्रांते भरूच ग्रामे अत्र आदिनारायण संवत्सरे नारायणायने शरद ऋतौ महामांगल्य फलप्रद मासोत्तम मासे आश्विन मासे कृष्ण पक्षे द्वितीयायां तिथौ सोमवासरे यथा यथम राशिस्थान स्थितेषु सर्वेषु ग्रहेषु
અહમ બોલો, અહમ યજમાનનું નામ હૃદયની અંદર લઈ લેવાનું. મમ આત્મનઃ શ્રુતિ સ્મૃતિ પુરાણોક્ત ફલપ્રાપ્તિ અર્થમ ધર્મ અર્થ કામ મોક્ષ ચતુર્વિધ પુરુષાર્થ ફલપ્રાપ્તિ અર્થમ શ્રીમન નારાયણ દેવતા પ્રીત્યર્થમ યથાશક્તિ યથામિલિત ઉપચાર દ્રવ્યૈ ભગવતઃ શ્રી સહિત નારાયણસ્ય પૂજનમ કરીષ્યે. મૂકી દો. ફરી જળ લઈ રાખવું. અસ્ય શ્રી ગાયત્રી મંત્રસ્ય નારદ ઋષિ ગાયત્રી છંદ શ્રી વિષ્ણુ પરમાત્મા દેવતા જ્ઞાનમ બીજમ ધ્યાનમ શક્તિ આજ્ઞા કીલકમ ચતુર્વર્ગ સિદ્ધિ અર્થે જપે વિનિયોગ. ન્યાસ કરવાના છે, મસ્તકે સ્પર્શ કરવો. નારદ ઋષયે નમઃ શિરસી મુખે ગાયત્રી છંદસે નમઃ મુખે હૃદયે શ્રી વિષ્ણુ પરમાત્મા દેવતાય નમઃ હૃદયે બંને પગે શ્રી ધ્યાન શક્તયે નમઃ પાદયો આખા શરીરે શ્રી આજ્ઞા કિલકાય નમઃ સર્વાંગે ઇતિ ઋષ્યાદિન્યાસ કરન્યાસ કરવા. શ્રી નારાયણાય ઇતિ અંગુષ્ટાભ્યામ નમઃ શ્રી વિદ્મહે ઇતિ તર્જનીભ્યામ નમઃ શ્રી વાસુદેવાય ઇતિ મધ્યમાભ્યામ નમઃ શ્રી ધીમહિ ઇતિ અનામિકાભ્યામ નમઃ શ્રી તન્નો વિષ્ણુરિતિ કનિષ્ઠિકાભ્યામ નમઃ બંને હાથની હથેળી શ્રી પ્રચોદયાદિતિ કરતલ કરપૃષ્ઠાભ્યામ નમઃ. ફરી ન્યાસ કરવા. હૃદયે શ્રી નારાયણાય ઇતિ હૃદયાય નમઃ મસ્તકે શ્રી વિદ્મહે ઇતિ શિરસે નમઃ શિખાયે શ્રી વાસુદેવાય ઇતિ શિખાય નમઃ બંને ભુજાએ શ્રી ધીમહિ ઇતિ કવચાય નમઃ આંખોએ શ્રી તન્નો વિષ્ણુ રીતિ નેત્રાભ્યામ નમઃ બે આંગળી મસ્તક ઉપર 3 વખત ફેરવી તાળી પાડી જવી. શ્રી પ્રચોદયાદિતિ અસ્ત્રાય ફટ. ડાબા હાથમાં ચોખા રાખવા, જમણો હાથ ઢાંકવાનો, જમણા ઢીચણ ઉપર મૂકવાનો. अपसर्पन्तु ते भूता ये भूता भूमि संस्थिता ये भूता विघ्न कर्ता रस्ते नश्यन्तु शिवाग्नया अपक्रामन्तु भूतानि पिशाचा सर्वतो दिशम सर्वेषाम विरोधेन पूजा कर्म समारभे. चारे दिशाમાં વેરી જવા. 3 વખત તાળી પાડી જવી. 3 વખત ડાબો પગ જમીન ઉપર પછાડવો. આ આંગળી પાણીમાં બોડી આખે સ્પર્શ કરી દેવાનો. હાથમાં ફૂલ ને ચોખા રાખવા. જે દેવનું નામ આવે એ દેવનું હૃદયમાં સ્મરણ કરવાનું. શ્રી રાધા કૃષ્ણાય નમઃ શ્રી હરિ કૃષ્ણાય નમઃ શ્રી લક્ષ્મીનારાયણાય નમઃ શ્રી નરનારાયણાય નમઃ શ્રીમન મહાગણાધિપતયે નમઃ શ્રી ઉમા મહેશ્વરાભ્યામ નમઃ શ્રી વાણી હિરણ્યગર્ભાભ્યામ નમઃ શ્રી કષ્ટભંજનાય નમઃ શ્રી કુલદેવેભ્યો નમઃ શ્રી ગ્રામદેવતાભ્યો નમઃ શ્રી ઇષ્ટદેવાય નમઃ શ્રી સર્વેભ્યો દેવેભ્યો નમઃ શ્રી સર્વેભ્યો બ્રાહ્મણેભ્યો નમઃ. આ રીતે પૃથ્વીને સ્પર્શ કરી રાખવો. વિશ્વાધારાસી ધરણી શેષનાગો પરિસ્થિતા ઉદ્ધૃતાસી વરાહેણ કૃષ્ણેન શતબાહુના. હાથમાં ફૂલને ચોખા રાખવા. કળશની સ્થાપના કરેલી છે. કળશનું હૃદયમાં ધ્યાન કરી અને પૂજન કરવું. કલશસ્ય મુખે વિષ્ણુ કંઠે રુદ્ર સમાશ્રિત મૂલે તત્ર સ્થિતો બ્રહ્મા મધ્યે માતૃગણા સ્મૃતા કુક્ષૌ તુ સાગરા સર્વે સપ્તદ્વીપા વસુંધરા ઋગ્વેદોથ યજુર્વેદ સામવેદો યથર્વણ ગંગે ચ યમુને ચૈવ ગોદાવરી સરસ્વતી કાવેરી નર્મદે સિંધો જલેસ્મિન સન્નિધિમ કુરુ સર્વે સમુદ્રા સરિતસ્તીર્થાની જલદાનદા આયામ તુ દેવ પૂજાર્થમ દુરિતક્ષય કારકા આવાહયામિ દેવેશ વરુણમ યાદસાપતિમ પાપનાશકરમ દિવ્યમ કલશેસ્મિન શુભાવહમ અસ્મિન કલશે વરુણમ સાંગમ સપરિવારમ સ આયુધમ
सशक्तिकम सतीर्थम आवाहयामी स्थापयामी पूजयामी। 8 वखत वम वम बोली जવું। वम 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 वरुणाय नमः। फरी आत्मा चोखा राखवा। प्रतिष्ठा सर्वदेवानां मित्रा वरुण निर्मिता प्रतिष्ठां ते करोम्यत्र कलशे दैवतैतः। अस्मिन् कलशे भो वरुण सुप्रतिष्ठितो वरदो भव। हाथ जोड़ी प्रार्थना करवी। नमो नमस्ते स्फटिक प्रभाय सुश्वेतहाराय सुमंगलाय सुपाशहस्ताय जशासनाय जलादिनाथाय नमो नमस्ते। ह्रीं वरुणाय नमः। प्रार्थना पूर्वक नमस्कारान् समर्पयामि। आत्मनिमा जळ लई राखवू। अनया पूजया वरुणः सांगः सपरिवारः प्रियतां न मम। દીવો પ્રગટાવી દેજો ને ત્યાં માચીસ આપી દો। હવે શંખની સ્થાપના કરેલી છે, ઘંટીની સ્થાપના કરેલી છે ને દીવો પ્રગટાવે છે એટલે હાથમાં ફૂલને ચોખા લઈ રાખવા। ત્રણેયને આપણે પૂજવાના છે, ત્રણેયને આપણે પ્રાર્થના કરવાની છે। સૌથી પહેલા શંખ પૂજન। ओम पांचजन्याय विद्महे पावमानाय धीमहि तन्नो शंख प्रचोदयात्। त्वं पुरा सागरोत्पन्नो विष्णुना विद्रुतः करे नादितः शत्रुनाशार्थं पांचजन्यं नमोस्तुते। फरी फूलने चोखा राखवा। घंटीने वधावी जवी। आगमार्थं तु देवानां गमनार्थं तु रक्षसां घंटनादं प्रकुर्वेत पश्चात् घंटां प्रपूजयेत्। अथ दीप पूजनम दीप प्रज्वलित करेलो छे। भो दीप देव रूपस्त्वं कर्म साक्षी विघ्नकृत यावत् कर्म समाप्ति स्यात् तावदत्र स्थिरो भव। अथ सूर्य पूजनम। हाथमा फूल ने चोखा राखी भगवान सूर्य नारायण नु ध्यान धरवू। ध्येय सदा सवितृमंडल मध्यवर्ती नारायण सरसिजासन सन्निविष्ट केयूरवान मकर कुंडलवान किरीटी हारी हिरणमय वपुर धृत शंख चक्र। ओम त्रिभुवन भास्कराय नमः। यथा शा विमला सर्वा सूर्य भास्कर भानुभि तथा शा सफला मह्यम कुरु नित्यं ममार्यतः। ओम सूर्यमंडलांतरवर्तिने भगवते श्री स्वामिनारायणाय नमो नमः। हस्तयो अर्घ्यं समर्पयामि। आचमनीमां जळ लई राखवू। अथ श्री गणपति पूजनम। करिष्यमाण महापूजा गणपति पूजन कर्मणि अधिकारार्थम देहन्यासान् करिष्ये। गणपति दादा हाथ में फूल ने चोखा ले राखो। ओम गणानां त्वा गणपति गुम हवामहे प्रियाणां त्वा प्रियपति गुम हवामहे निधीनां त्वा निधिपति गुम हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लंबोदरश्च विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो बालचंद्रो गजानन। द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। ओम श्री रिद्धि सिद्धि सहित श्रीमन महागणाधिपतये नमः। चढ़ावी હવે ફૂલ લઈ લેજો। ગણપતિ દાદાને મૂર્તિને સ્પર્શ કરી રાખો। सुमुखाय नमः गणाधिपाय नमः उमापुत्राय नमः गजाननाय नमः लंबोदराय नमः हरसूनवे नमः गजकर्णाय नमः वक्रतुंडाय नमः गुहाग्रजाय नमः एकदंताय नमः विकटाय नमः विनायकाय नमः कपिलाय नमः गजदंताय नमः विघ्नराजाय नमः बटवे नमः सुराग्रगण्याय नमः हेरंबाय नमः महागणपतये नमः।
હાથમાં ફૂલને ચોખ્ખા રાખવા, ગણપતિ મહારાજનું રિદ્ધિ સિદ્ધિ સહિત ધ્યાન કરવું. શ્વેતાંગમ શ્વેત વસ્ત્રમ સિતકુસુમ ગણૈ પૂજિતમ શ્વેત ગંધૈ ક્ષીરાબ્ધૌ રત્નદીપૈ સુરતરુ વિમલે રત્નસિંહાસનસ્થમ દોર્ભી પાશાંકુશેષ્ટા ભયદ્રુતરુચિરમ ચંદ્રમૌલિમ ત્રિનેત્રમ ધ્યાયેત શાંત્યર્થમીશમ ગણપતિમમલમ શ્રી સમેતમ પ્રસન્નમ શ્રીમન મહાગણાધિપતયે નમઃ ધ્યાયામી. ફરી ચોખા રાખવા, આવાહન કરવું. એ વિઘ્નેશ્વર વિઘ્ન શાંત્ય પાશાંકુશાબ્જાન વરદમ દધાનમ સર્પાક્ષ સૂત્રાવર મંદ મૂર્તે રક્ષાધ્વરન્નો ભગવન નમસ્તે આવાહનમ સમર્પયામી. ફરી ચોખા રાખવા, પ્રતિષ્ઠા કરવી. પ્રતિષ્ઠા સર્વદેવાનાં મિત્રા વરુણ નિર્મિતા પ્રતિષ્ઠાં તે કરોમ્યત્ર મંડલે દૈવતૈ સહ સુપ્રતિષ્ઠિતો વરદો ભવ. ફૂલ લેવા, ગણપતિ મહારાજને આસન અર્પણ કરીએ છીએ. રમ્યમ સુશોભનમ દિવ્યમ સર્વ સૌખ્ય કરમ પરમ આસનમ ચ મયા દત્તમ ગૃહાણ પરમેશ્વર આસનમ સમર્પયામી. હવે ચમચીમાં જળ લઈ ગણપતિ દાદા ઉપર ચરણમાં જળ ચડાવવાનું અને રિદ્ધિ સિદ્ધિ ઉપર પણ જળ ચડાવવાનું. શીતોદકમ નિર્મલમ ચ સર્વ સૌગંધ સંયુતમ પાદ પ્રક્ષાલનાર્થાય દત્તમ તે પ્રતિગૃહ્યતામ પાદ્યમ સમર્પયામી. ફરી આચમનીમાં જળ લેવું, ચંદન વાળું ફૂલ કરીને મૂકી જવું. લારી ચંદન ગણપતિ દાદાના હાથ ઉપર જળ ચડાવવાનું છે. તામ્રપાત્રે સ્થિતમ તોયમ ગંધ પુષ્પ ફલાન્વિતમ સહિરણ્યમ દદામ્યર્ઘ્યમ ગૃહાણ ગણનાયક અર્ઘ્યમ સમર્પયામી. ફરી જળ લેવું, ગણપતિ મહારાજના સુંઢે સ્પર્શ કરી જવો. ચલમ દત્તમાચમનીયાર્થમ ગૃહાણ પરમેશ્વર આચમનીયમ સમર્પયામી. હવે ગણપતિ દાદાના મસ્તકે જળ ચડાવજો, સ્નાન કરાવવાનું. ગંગાદિ સર્વ તીર્થેભ્યો મયા પ્રાર્થનયા ઋતમ તોયમે તત્સુખ સ્પર્શ સ્નાનાર્થમ પ્રતિગૃહ્યતામ શુદ્ધોદક સ્નાનમ સમર્પયામી. ફરી જળ ચડાવી જવું, આચમનીયમ સમર્પયામી. પંચામૃત લેજો. અથ પંચામૃત સ્નાનમ પયોદધિઘૃતમ ચૈવ મધુ શર્કરયાયુતમ પંચામૃતમ મયા નીતમ સ્નાનાર્થમ પ્રતિગૃહ્યતામ મિલિત પંચામૃત સ્નાનમ સમર્પયામી. રિદ્ધિ સિદ્ધિ. બે ચમચી જળ ચડાવી જવું. શુદ્ધોદક સ્નાનમ સમર્પયામી આચમનીયમ સમર્પયામી. ફરી પંચામૃત લેવું. દૂધથી સ્નાન કરાવીએ છીએ. કામધેનો સમુદ્ભૂતમ સર્વેષામ જીવનમ પરમ પાવનમ યજ્ઞ હેતુશ્ચ પય સ્નાનાર્થમ અર્પિતમ પય સ્નાનમ સમર્પયામી. બે ચમચી જળ ચડાવી જવું. શુદ્ધોદક સ્નાનમ સમર્પયામી આચમનીયમ સમર્પયામી. ફરી પંચામૃત લેવું. દહીંથી સ્નાન કરાવીએ છીએ. પયસસ્તુ સમુદ્ભૂતમ મધુરામલમ શશિપ્રભમ દધ્યાનિતમ મયા પ્રીત્યા સ્નાનાર્થમ પ્રતિગૃહ્યતામ દધિ સ્નાનમ સમર્પયામી. બે ચમચી જળ ચડાવવું. શુદ્ધોદક સ્નાનમ સમર્પયામી આચમનીયમ સમર્પયામી. ફરી પંચામૃત લેવું. ઘીથી સ્નાન કરાવીએ છીએ. નવનીત સમુત્પન્નમ સર્વ સંતોષકારકમ ઘૃતમ તુભ્યમ પ્રદાસ્યામિ સ્નાનાર્થમ પ્રતિગૃહ્યતામ. બે ચમચી જળ ચડાવી જવું. શુદ્ધોદક સ્નાનમ સમર્પયામિ આચમનીયમ સમર્પયામિ. ફરી પંચામૃત લેવું. મધથી સ્નાન કરાવીએ છીએ. તરુ પુષ્પ સમુદ્ભૂતમ સુસ્વાદુ મધુરમ મધુ તેજ પુષ્ટિકરમ દિવ્યમ સ્નાનાર્થમ પ્રતિગૃહ્યતામ મધુ સ્નાનમ સમર્પયામિ. બે ચમચી જળ ચડાવવું. શુદ્ધોદક સ્નાનમ સમર્પયામિ આચમનીયમ સમર્પયામિ. ફરી પંચામૃત લેવું. ખાંડથી સ્નાન કરાવીએ છીએ. ઇક્ષુસાર સમુદ્ભૂતા શર્કરા પુષ્ટકારિકા મલાપહારિકા દિવ્યા સ્નાનાર્થમ પ્રતિગૃહ્યતામ શર્કરા સ્નાનમ સમર્પયામિ. બે ચમચી જળ ચડાવવું. શુદ્ધોદક સ્નાનમ સમર્પયામિ આચમનીયમ સમર્પયામિ. પેલામાં ચંદન વાળું પાણી છે, એક ચમચી લઈ.
मलयाचल संभूतं चंदना गरु संभवं गंधोदकं मया दत्तं स्नानार्थं प्रतिगृह्यताम् गंधोदक स्नानं समर्पयामि शुद्धोदक स्नानं समर्पयामि आचमनीयं समर्पयामि फरी पाणी लई लेજો नाना सुगंधि द्रव्यं च चंदनं रजनीयुतम् उद्वर्तनं मया दत्तं स्नानार्थं प्रतिगृह्यताम् उद्वर्तन स्नानं समर्पयामि शुद्धोदक स्नानं समर्पयामि आचमनीयं समर्पयामि चंदनનો ચાંદલો કરી દેજો આ રીતે चंदनं समर्पयामि फूल चढ़ावी जवा ऋतुकालोद्भवानी पुष्पाणि समर्पयामि आत्मनिमा जल लई राखवू धूपम आग्रापयामि दीपम दर्शयामि आमा मूकी दो एक लाडू आमा मूकी दो आचमनीमा जल लई राखवू गम गणपतये नमः नैवेद्यम निवेदयामि गणपति महाराज ने जमाड़वा ओम प्राणाय नमः अपानाय नमः व्यानाय नमः उदानाय नमः समानाय नमः एक चमची जल मूकी जऊ मध्ये पानीयम समर्पयामि फरी जमाड़वा प्राणाय नमः अपानाय नमः व्यानाय नमः उदानाय नमः समानाय नमः 3 वखत जल मूकी जऊ उत्तरापोषणम हस्त प्रक्षालनम मुख प्रक्षालनम समर्पयामि चंदनना छाटा नाखी जवा गणपति ऊपर करोद्वर्तनार्थे चंदनम समर्पयामि आचमनीमा जल लई राखवू मुखवासार्थे पुगी फल तांबूल हिरण्य गर्भ दक्षिणां समर्पयामि बे हाथ जोड़ी स्तुति करवी वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्व कार्येषु सर्वदा आचमनीमा जल लई राखवू अनेन यथा ज्ञानेन यथा शक्ति कृतेन पंचामृत स्नानांग भूत पंचोपचार पूजनाख्येन कर्मणा श्री सिद्धि बुद्धि सहित भगवान गणेश प्रियतां न मम હવે પેલું ગણપતિને ફૂલ ચડાવેલું છે ને એક ફૂલ લઈ સૂંઘી અને ડાબી બાજુ મૂકી દેવાનું હાથ ધોઈ અને બીજું ફૂલ ચડાવી દેવાનું बीजू फूल चढ़ावी दीजिए गंध पुष्पाभ्यां संपूजयामि अथ अभिषेक स्नानम चंदन ना पानी थी धीरे धीरे चढ़ाओ प्रणम्य शिरसा देवं गौरी पुत्रं विनायकं भक्तावासं स्मरे नित्यं मायु कामार्थ सिद्धये प्रथमं वक्रतुंडं च एकदन्तं द्वितीयकं तुतुल्यं कृष्णपिंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचंद्रं च दशमं तु विनायकं एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्ट सर्वोपद्रव शान्तिर्भवतु अमृताभिषेकोस्तु स्नानं समर्पयामि 2 चमची जल चढ़ावी जाऊ शुद्धोदक स्नानं समर्पयामि आचमनीयं समर्पयामि नवडावी दो
રોટલો પડ્યો આપી દેજો. डिश बेज डिश लाया था. विद दिस वस्त्र. सर्वभूषादिके सौमे लोक लज्जा निवारणे मयोपपादिते तुभ्यं गृह्यतां वाससि त्वया वस्त्रोपवस्त्रं समर्पयामि. एक चमची जळ मुकी जाऊ. वस्त्रोपवस्त्रांचे आचमनीयम समर्पयामि. यज्ञोपवीत. नव अभिस्तंतुभिर्युक्तम त्रिगुणम देवतामयम उपवीतम मया दत्तम गृहाण परमेश्वर. यज्ञोपवीतम समर्पयामि. एक चमची जळ मुकी जाऊ. आचमनीयम समर्पयामि. चंदनना चांदला करी जवा. श्रीखंडम चंदनम दिव्यम गंधाढ्यम सुमनोहरम विलेपनम मया पूजनाय प्रगृह्यताम. चोखा चढाववा. अक्षतास्तंडुला शुभ्रा कुंकुमाक्ता सुशोभना मया निवेदिता भक्त्या तान गृहाण कृपां कुरु. अक्षतान् समर्पयामि. फूल लई लेवा. उद्वर्तनार्थ दत्तं ते मया प्रीत्या गणेश्वर सुगंधितैलं कार्पासं संगृहाण सुरेश्वर. माल्यादीनि सुगंधीनि मालत्यादीनि वै प्रभो मया नीतानि पुष्पाणि गृह्यन्तां पूजनायते. ऋतुकालोद्भवानि पुष्पाणि समर्पयामि. फरी फूल लेवा. दुर्वाह्यमृत संपन्ना शतमूला शतांकुरा शतं पातक संहत्री शतमायुष्यवर्धिनी दुर्वांकुरान् समर्पयामि. હવે પૂજ્યામી આવે એટલે ચોખાના બબ્બે દાણા ચડાવજો ત્યાં. ह्रीं गणेश्वराय नमः पादौ पूजयामि. ह्रीं विघ्नराजाय नमः जानुनी पूजयामि. ह्रीं आखुवाहनाय नमः उरु पूजयामि. ह्रीं हेरंबाय नमः कटिं पूजयामि. ह्रीं कामारिसूनवे नमः नाभिं पूजयामि. ह्रीं लंबोदराय नमः उदरं पूजयामि. ह्रीं गौरीसुताय नमः स्तनौ पूजयामि. ह्रीं गणनायकाय नमः हृदयं पूजयामि. ह्रीं स्थूलकण्ठाय नमः कण्ठं पूजयामि. ह्रीं स्कंदाग्रजाय नमः स्कंदौ पूजयामि. ह्रीं पाचहस्ताय नमः हस्तौ पूजयामि. ह्रीं गजवक्त्राय नमः वक्त्रं पूजयामि. ह्रीं विघ्नहर्त्रे नमः ललाटं पूजयामि. ह्रीं सर्वेश्वराय नमः शिरः पूजयामि. ह्रीं गणाधिपाय नमः सर्वांगं पूजयामि. आ पूजा पो थोड़ो थोड़ो चढ़ावी जवो. अबीलं च गुलालं च चंदनमेव च नाना परिमल द्रव्ये प्रियतां परमेश्वर. सौभाग्य द्रव्याणि समर्पयामि. आचमनीमा जळ लई राखवो. धूपं गृहाण देवेश चंदनागरु संयुतं गुग्गुलेन समायुक्तं मया नीतं हि भक्तित. कार्पासवर्तिना युक्तं गोघृतेन प्रपूरितं दीपं गृहाण देवेश मम गृहं प्रकाशय. धूपदीपं समर्पयामि. ले लो नैवेद्य मुखी दे दो. आचमनीमा जळ लई राखवो. शर्करा खंड खाद्यादि दधीक्षीर घृतादिभिः आहारैर्भक्ष्य भोज्यैश्च नैवेद्यं प्रतिगृह्यताम्.
ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। नाभ्या आसीदन्तरिक्षगुं शीर्ष्णो द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाः कल्पयन्। नैवेद्यं निवेदयामि पोषणं समर्पयामि। 5 वखत जमाड़वा। ओम प्राणाय नमः, ओम अपानाय नमः, ओम व्यानाय नमः, ओम उदानाय नमः, ओम समानाय नमः। मध्ये पानीयं समर्पयामि। फरी जमाड़वा। ओम प्राणाय नमः, ओम अपानाय नमः, ओम व्यानाय नमः, ओम उदानाय नमः, ओम समानाय नमः। 3 वखत जल मूकी जाऊ। उत्तरा पोषणम हस्त प्रक्षालनम मुख प्रक्षालनम समर्पयामि। चंदन ना छाटा नाखी जवा। कस्तूरी कुंकुमोपेतम गोरोचन समन्वितम करांगोद्वर्तनम गंधम गृहाण गणनायक। 1 चमची जल मूकी जाऊ। नैवेद्यांते आचमनीयम समर्पयामी। मुखवास मुकेलो छे, आपणे खाली जल लई राखजो आचमनीमां। तांबूलम गृह्यताम देव ऐलाचूर्ण समन्वितम पूगी फलयुतम दिव्यम मया दत्तम च भक्तितः तांबूलम समर्पयामी। फल फूल लई राखजो। इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफलावाप्ति भवेत् जन्मनि जन्मनि। हिरण्यपुष्पं मद्दत्तं दक्षिणार्थं प्रयत्नत गृहाण देव देवेश प्रसीद परमेश्वर। फलार्घ्यं तथा च दक्षिणां समर्पयामि। ले लो स्वामी। अथ आरार्तिकम्। ने चांदलो करी देजो। विघ्न विनायक देवनी जय। आरती। जय गणेश जय गणेश जय गणेश देवा माता जाकी पार्वती पिता महादेवा। जय गणेश जय गणेश जय गणेश देवा माता जाकी पार्वती पिता महादेवा। एकदंत दयावंत 4 भुजाधारी एकदंत दयावंत 4 भुजाधारी माथे सिंदूर सोहे मूस की सवारी माथे सिंदूर सोहे मूस की सवारी। जय गणेश जय गणेश जय गणेश देवा माता जाकी पार्वती पिता महादेवा। अंधन को आंख देत कोढ़िन को काया अंधन को आंख देत कोढ़िन को काया। बांझन को पुत्र देत निर्धन को माया बांझन को पुत्र देत निर्धन को माया। जय गणेश जय गणेश जय गणेश देवा माता जाकी पार्वती वा। पान चढ़े फल चढ़े और चढ़े मेवा पान चढ़े फल चढ़े और चढ़े मेवा। लड्डुवन का भोग लगे संत करे सेवा लड्डुवन का भोग लगे संत करे सेवा। जय गणेश जय गणेश जय गणेश देवा। सूर श्याम शरण आए सफल की दे सेवा सूर श्याम शरण आए सफल की दे सेवा। जय गणेश जय गणेश जय गणेश देवा माता जाकी पार्वती पिता महादेवा माता जाकी पार्वती पिता महादेवा। थाली में मूकी देवी आरती जल थी प्रदक्षिणा करी देवी। जले न प्रदक्षिणी कृत्य फूल लई आरती आपी देवी। निराजनम समर्पयामी देवाभिवंदनम देवाभिवंदनम। आरती लई लेवी। आत्माभिवंदनम
हाथ धोई नाखवा हस्त प्रक्षालनम प्रदक्षिणा करिए छे एवी भावना करिए अने हाथ जोड़ी राखवा सप्तास्यासन परिदय स्त्री सप्त समिदः कृतः देवायज्ञं तन्वाना अबध्नन् पुरुखं पशुं प्रदक्षिणां समर्पयामि नमस्कार करी जवा नमः सर्वहितार्थाय जगदाधार हेतवे साष्टांगोऽयं प्रणामस्ते प्रयत्नेन मया कृत नमस्कारान् समर्पयामि आम राखजो विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्दिताय नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते मंत्र पुष्पांजलिं समर्पयामि हाथ जोड़ीने प्रार्थना करवी रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक्य रक्षक भक्तानाम भयंकर्ता त्राता भव भवार्णवात् नमस्ते ब्रह्म रूपाय विष्णु रूपाय ते नमः नमस्ते रुद्र रूपाय करी रूपाय ते नमः लंबोदर नमस्तुभ्यं सततं मोदक प्रिय निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा प्रार्थना पूर्वक नमस्कारान् समर्पयामि आत्मनिमा जल दई राखवू अनया पूजया श्री गणेश सांग सपरिवार प्रियताम नमः त्रण वखत पानी सूंघी अने मूकी देजो ह्रीं अवतारिणे स्वामिनारायणाय नमः ह्रीं अवतारिणे स्वामिनारायणाय नमः ह्रीं अवतारिणे स्वामिनारायणाय नमः हाथ धोई नाखवा त्रण वखत प्राणायाम करी जवा अथ भगवत ध्यानम भगवान हृदय में स्मरण करी जाऊ हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपाद सभूमि गुम सर्वतः स्पृत्वा चतिष्ठदशांगुलम श्रीकृष्णं द्विभुजं किशोर वयसं धार्मे सुपद्मे क्षणं सस्मेराब्जमुखं स्वभक्त समितौ सिंहासने राजितं वक्तैकेसरचन्दने बहुविधे हारावतंसादिभिः पुष्पै पूजितमादरेण हृदये शुक्लांबरं चिन्तये भगवते श्री स्वामिनारायणाय नमः ध्यायामि। उत्तिष्ठोत्तिष्ठ गोविंद उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकांत त्रैलोक्यं मंगलं कुरु एकांतिकस्य धर्मस्य रक्षणाय धरातले प्रादुर्भूय सहस्वीयै कृष्णमावाहयाम्यहम् आगच्छ भगवन् देव स्वस्थानात् परमेश्वर अहं पूजां करिष्यामि सदा त्वं सम्मुखो भव। हाथमा चोखा राखवा भगवानનું आवाहन करवू भक्तानाम भयंकरं प्रियतमं स्वानां समूर्तिप्रदं धार्मे स्वां पुरुषोत्तमं सुखनिधिं चावाहनीयं सदा भियं भागवताख्यधर्ममवितुं प्राकट्यमाप्तं क्षितौ सर्वेषां कुरुमङ्गलस्य विदये यावाहयामि प्रभो आगच्छ सहजा यावत् पूजा करिष्येऽहं तावत् त्वं सन्निधो भव। स्वामिनारायणाय नमः आवाहयामि स्थापयामि पूजयामि। भगवान ने आसन अर्पण करवू फूल लई राखवा पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वस्तेषानो यदन्नेनातिरोहति रत्नेन्द्रैखचिते सुवर्णरचिते सिंहासने भासुरे रम्ये देव विनिर्मितेति वितते सोपान संराजिते सिंहाकार पदाष्टकेति मृदुले दासेन दत्ते मया सद्भिर्रत्कमले निवासित उरु प्रेम्णा निषीद प्रभो आसनं समर्पयामि। હવે પૂજ્યામી આવે એટલે ચોખાના બબ્બે દાણા
चढ़ावतो श्री धर्मज्ञानाभ्यां नमः। ओम वैराग्य ऐश्वर्याभ्यां नमः। ओम मनाय नमः। ओम बुद्ध्यै नमः। ओम चित्ताहंकाराभ्यां नमः। ओम रजोगुणाय नमः। ओम सत्वगुणाय नमः। ओम तमोगुणाय नमः। ओम विमलायै नमः। ओम उत्कर्षिणे नमः। ओम ज्ञानायै नमः। ओम क्रियायै नमः। ओम योगायै नमः। ओम प्रहव्यै नमः। ओम सत्यायै नमः। ओम ईशानायै नमः। ओम अनुग्रहायै नमः। श्री राधा कृष्णाभ्यां नमः। श्री संकर्षणाय नमः। श्री प्रद्युम्नाय नमः। श्री अनिरुद्धाय नमः। पूर्वे श्री वामन बुद्धाभ्यां नमः। अग्निकोणे श्री कल्की परशुरामाभ्यां नमः। दक्षिणे श्री हयग्रीववराहाभ्यां नमः। नैऋत्य कोणे श्री मत्स्यकूर्माभ्यां नमः। पश्चिमे श्री धन्वन्तरि नृसिंहाभ्यां नमः। वायव्य कोणे श्री हंस दत्तात्रेयाभ्यां नमः। उत्तरे श्री व्यास गणपतिभ्यां नमः। ईशान कोणे श्री कपिल सनत कुमाराभ्यां नमः। पूर्वे श्री विश्वक्सेन गरुडाभ्यां नमः। अग्निकोणे श्री प्रबल बलाभ्यां नमः। दक्षिणे श्री कुमुद कुमुदाक्षाभ्यां नमः। नैऋत्य कोणे श्री सुनंदनंदाभ्यां नमः। पश्चिमे श्री श्रुतदेवजयंताभ्यां नमः। वायव्य कोणे श्री विजयजयाभ्यां नमः। उत्तरे श्री प्रचंड चंडाभ्यां नमः। ईशान कोणे श्री पुष्पदंत सात्वताभ्यां नमः। श्री अणिम्ने नमः। श्री लधिमायै नमः। श्री प्राप्त्यै नमः। श्री प्राकाम्यै नमः। श्री महिमायै नमः। श्री ईशितायै नमः। श्री वशितायै नमः। श्री कामावसायितायै नमः। पूर्वे श्री ऋग्वेदाय नमः। दक्षिणे श्री यजुर्वेदाय नमः। पश्चिमे श्री सामवेदाय नमः। उत्तरे श्री अथर्ववेदाय नमः। अग्निकोणे श्री धर्मशास्त्राय नमः। नैऋत्य कोणे श्री सांख्यशास्त्राय नमः। वायव्य कोणे श्री योगशास्त्राय नमः। ईशान कोणे श्री पंचरात्र शास्त्राय नमः। श्री कलामरीचिभ्यां नमः। श्री अनसूया अत्रिभ्यां नमः। श्री श्रद्धा अंगिराभ्यां नमः। श्री हविर्भुर्पुलस्त्याभ्यां नमः। श्री गतिपुलहाभ्यां नमः। श्री क्रियाकृतुभ्यां नमः। श्री ख्याति भृगुभ्यां नमः। श्री अरुंधति वसिष्ठाभ्यां नमः। पूर्वे श्री इंद्राय नमः। अग्निकोणे श्री अग्निदेवाय नमः। दक्षिणे श्री यमदेवाय नमः। नैऋत्य कोणे श्री नैऋत देवाय नमः। पश्चिमे श्री वरुण देवाय नमः। वायु कोणे श्री वायुदेवाय नमः। उत्तरे श्री कुबेराय नमः। ईशान कोणे श्री ईशान महादेवाय नमः। पूर्वे श्री सूर्याय नमः। अग्निकोणे श्री शुक्राय नमः। दक्षिणे श्री भौमाय नमः। नैऋत्य कोणे श्री राहु केतुभ्यां नमः। पश्चिमे श्री शनैश्चराय नमः। वायु कोणे श्री चंद्राय नमः। उत्तरे श्री बुधाय नमः। ईशान कोणे श्री गुरवे नमः। ओम शंखाय नमः। ओम चक्राय नमः।
ओम पद्माय नमः ओम गदायै नमः फळ आपजो स्वामी चमचीमां जळ लई राखजो અને ફળની જોડે ફૂલ લઈ રાખો श्री सूर्यादि आवरण देवताभ्यो नमः सकलोपचारार्थे गंधाक्षत पुष्पाणि धूपम दीपम नैवेद्यम फलम तांबूलम दक्षिणाम आरार्थिक्यम समर्पयामि ददताभीष्ट सिद्धिं मे भगवदनुवर्तिनः युष्मान संपूज्य वंदेहम हरि सेवा समुत्सुकः आत्मनिमा जळ लई राखवू अनेन अर्चनेन आवरण देवता प्रियताम न मम ठाकुरजी लाओ थाली लई लो साइड में हो पानी लई राखजो जोड़े वाटकी आचमनी में लई राखो जो पकड़ी राखो अस्य श्री गायत्री मंत्रस्य नारद ऋषि गायत्री छंदः श्री विष्णु परमात्मा देवता ज्ञानम बीजम ध्यानम शक्ति आज्ञा कीलकम चतुर्वर्ग सिद्ध्यर्थे जपे विनियोगः स्वामी હવે ફૂલ લઈ અને ભગવાનના મસ્તકે સ્પર્શ કરવાનો भगवान मस्तके श्री नारद ऋषये नमः शिरसे मुखे श्री विष्णु परमात्मा देवताय श्री गायत्री छंदसे नमः मुखे हृदये श्री विष्णु परमात्मा देवताय नमः हृदये चरणमा श्री ध्यान शक्तये नमः पादयोः आखा शरीरे श्री आज्ञा किलकाय नमः सर्वांगे फरी फूल लेवा भगवानना हाथनो स्पर्श करी राखवो श्री नारायणाय इति अंगुष्टाभ्याम नमः श्री विद्महे इति तर्जनीभ्याम नमः श्री वासुदेवाय भ्याम नमः श्री धीमहि इति अनामिकाभ्याम नमः श्री तन्नो विष्णुरिति कनिष्ठिकाभ्याम नमः श्री प्रचोदयादिति करतल करपुष्टाभ्याम नमः फरी फूल लेवाना भगवानना हृदय स्पर्श करवाना श्री नारायणाय इति हृदयाय नमः श्री मस्तके श्री विद्महे इति शिरसे नमः शिखाये श्री वासुदेवाय इति शिखाये नमः बन्ने खभाये श्री धीमहि इति कवचाय नमः आँखोये श्री तन्नो विष्णुरिति नेत्राभ्याम नमः मूकी दो फूल बे आंगળી 3 વખત ભગવાનના માથે ફેરવી તાળી પડી श्री प्रचोदयादिति अस्त्राय फट હવે આચમનીમાં જળ લેવાનું ભગવાનના ચરણ ઉપર જળ ચડાવો ધીરે ધીરે ओम एतावानस्य महिमा तो जायाश्च पुरुखः पादोस्य विश्वभूतानि त्रिपादस्यामृतं दिवि पाद्यं समर्पयामि आत्मनीમાં જળ લેવાનું ચંદનવાળું ફૂલ આ ભગવાનના હાથ ઉપર ચડાવજો त्रिपादोर्ध्व उदयित पुरुखः पादोस्तेहा भवत् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि नित्यं शेष विधीश देव मुनिभिः प्रेमणार्चितांग्री हरे जातः साधु जनान् वृषस्य सुखिनः कर्तु गृहे त्वं स्वयं दुर्वा पद्म पवित्र सर्षपयव
श्रीखंड पुष्पाक्षतै युक्तम कांचन भाजनस्तमुदकम यर्घ्यम गृहाणत्विदम अर्घ्यम समर्पयामी। फरी जळ लेવું, ભગવાનના મુખે સ્પર્શ કરી રાખવો। ततो विराड जायत विराजो अधिपूरुख सजातो अत्यरिच्यत पश्चात भूमि मथो पुरः आचमनीयम समर्पयामी। चढ़ावी दो। હવે મસ્તક ઉપર ધીરે ધીરે જળ ચડાવજો। तस्माद्यज्ञात् सर्वहुतः संवृतं पृखदाज्यं पशुंस्ताश्चक्रे वायव्या नारण्य ग्राम्याश्च ये गंगादि सर्वतीर्थेभ्य आनीतैश्च शुभैर्जलैः स्नाप्यते सहजानंद भगवन् दीनवत्सलः। भगवते श्री स्वामिनारायणाय नमः। मलापकर्ष स्नानं समर्पयामि। હવે પંચામૃત। ओम पंचनद्यः सरस्वतीमपीयन्ति सस्रोतसः सरस्वती तु पंचधासो देशे भवत्सरितः पयोदधिघृतं चैव मधुशर्करयान्वितं पंचामृतं मया नीतं स्नानार्थं मिलित पंचामृत स्नानं समर्पयामि। 2 चमची जळ चढ़ावी जવું। शुद्धोदक स्नानं समर्पयामि। आचमनीयं समर्पयामि। फरी पंचामृत लेવું, दूधથી स्नान करावीए छीए। ओम पय पृथिव्यां पय औषधीषु पयो दिव्यं तरिक्षे पयोदः प्रदिस्वतिः प्रदिश संतुमयम् सौरभेयी समुत्पन्नं देवर्षि पितृतृप्तिदं स्नानार्थं च पयो दत्तं स्वीकुरु धर्मनंदन भगवनं समर्पयामि। 2 चमची जळ चढ़ावी। शुद्धोदक स्नानं समर्पयामि। आचमनीयं समर्पयामि। फरी पंचामृत लेવું, દહીંથી સ્નાન કરાવીએ છીએ। ओम दधि क्रावणो अकारिशम जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत् प्रण आयुगुंशितारिषत् पयसस्तु समुद्भूतं सर्वदेव प्रियं दधि भगवन् सहजानंद स्नानार्थं प्रतिगृह्यताम्। दधि स्नानं समर्पयामि। 2 चमची जळ चढ़ावવું। शुद्धोदक स्नानं समर्पयामि। आचमनीयं समर्पयामि। फरी पंचामृत लेવું, ઘીથી स्नान करावीए छीए। ओम घृतं मिमिक्षे घृतमस्य योनिर्घृते श्रितो घृतमवस्य धाम अनुष्वधमावः मादयत्स्व स्वाहा कृतं वृषभवक्षिहव्यम् सर्पिषा सहजानंद स्नपनं क्रियते मया प्रसीद देव देवेश स्वामिनारायण प्रभो। घृत स्नानं समर्पयामि। शुद्धोदक स्नानं समर्पयामि। आचमनीयं समर्पयामि। फरी पंचामृत लेવું, મધથી સ્નાન કરાવીએ છીએ। ओम मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वौषधिः मधुनक्तमुतोषसो मधुमत्पार्थिव गुम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमा अस्तु सूर्यः माध्वीर्गावो भवन्तु नः इदं मधुगृहाणत्वं दत्तं ते तुष्टये मया तेजः पुष्टिकरं सर्वे स्वामिनारायणाय नमः। मधुस्नानं समर्पयामि। 2 चमची जळ चढ़ावी जવું। शुद्धोदक स्नानं समर्पयामि। आचमनीयं समर्पयामि। फरी पंचामृत लेવું, ખાંડથી સ્નાન કરાવીએ છીએ। ओम अपागुम रसमुद्वयसं सूर्यै संतगुं समाहितम् अपागुम रसस्य यो रसस्तमवो गृह्णाम्युत्तममुपयामगृहीतो सिन्द्रायत्वाजुष्टं गृह्णाम्येषते योनि रिन्द्रायत्वां जुष्टतमम् इक्षुसार समुद्भूतां शर्करा पुष्टिकारिकां स्नानार्थं च मया नीता गृहाण धर्मनंदन शर्करे स्वामिनारायणाय नमः समर्पयामि। 2 चमची जळ चढ़ावी दઉં। शुद्धोदक स्नानं समर्पयामि। आचमनीयं समर्पयामि। चंदन वाळું पाणी।
पंचामृत लई लो सर. मलयाचल संभूतं चंदनाजल संभवं चंदनं देवदेवेश स्नानार्थं प्रतिगृह्यताम्. नारायणाय नमः. गंधोदक स्नानं समर्पयामि. 2 चमची जळ चढावी जाऊ. शुद्धोदक स्नानं समर्पयामि. आचमनीयं समर्पयामि. फरी चंदन वाळू जळ लेऊ. नाना सुगंधि द्रव्यं च चंदनं रजनीयुतम् उद्वर्तनं मया दत्तं स्नानार्थं प्रतिगृह्यताम्. 2 चमची जळ चढावी जाऊ. शुद्धोदक स्नानं समर्पयामि. आचमनीयं समर्पयामि. હવે ભગવાનને ચંદનનો તાંડલો કરી જવાનો. ચોખાને ફૂલ ચડાવી જવા. પેલું કેસર જળ પેલામાં વાટકીમાં આપી એટલે વાટકીથી જ કરી દેશે ને ધીરે ધીરે. वाटकीથી धीरे धीरे धीरे. हरिः ओम. सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् सभूमि गों सर्वतः स्मृत्वा च तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्तेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदय पुरुषः पादोश्चेहा भवत् पुनः ततो विश्वं व्यक्रामत्साचनानशने अभि ततो विराड जायत विराजो अधिपूरुषः सजातो अत्यरिष्यत पश्चात् भूमिमथो पुरः तस्माज्जज्ञात् सर्वहुतः संवृतं पृखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्य ग्राम्याश्च ये तस्माज्जज्ञात् सर्वहुतरुचः सामानि जग्निरे छन्दां गुंसिदग्निरे तस्माद्यजु तस्मादजायत तस्मादश्वा अजायन्त एकेशो भयादतः गावो जग्निरे तस्मात् तस्मात् जाता अजावयः. पाणी आपजो साम. तम यज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये यत्पूरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किं रूपादा उच्यते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः उरुतदस्य यद्वैश्यः पद्भ्यां गुं शूद्रो अजायत चंद्रमा मनसो जातो चक्षुः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं कृष्णो द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकार कल्पयन् यत्पूरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाजं ग्रीष्म इद्मः शरद्दविः सप्तास्यासन् परिदयस्त्री सप्त समिदः कृतः देवा यज्ञं तनवाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः. नमो नमः श्री हरे बुद्धिदाय दयावते भक्ति धर्मांग जाताय भक्तकल्प सुगंधा पुष्पहारादे विविधैरूपहारकै संपूजिताय भक्तोभै सीतांबर धराय च
नाम्नामष्टोत्तरशतं चतुर्वर्गमभीप्सितं सद्य फलप्रदं नृणां तस्य वक्ष्यामि तत्पते अस्य श्रीजनमङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनामस्तोत्रमन्त्रस्य श्रीशतानन्द ऋषिः अनुष्टुपछन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति किलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः वर्णिवैशरमणीय दर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये श्रीकृष्ण श्रीवासुदेवो नरनारायण प्रभु भक्ति धर्मात्मजो जन्मा कृष्ण नारायणो हरे हरे कृष्ण घनश्यामो धार्मिको भक्तिनंदन बृहद्व्रतधर शुद्धो राधा कृष्णेष्ट दैवता मरुत्सोत प्रिय काली भैरवादिति भीषण जितेन्द्रियो जिताहार तीव्र वैराग्य आस्तिक योगेश्वरो योग कला प्रवृत्ति रति धैर्यवान ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चित क्षमानिधि सदोन्निद्रो ध्यान निष्ठ तपप्रिय सिद्धेश्वर स्वतंत्रश्च ब्रह्म विद्या प्रवर्तक पाषण्डोच्छेदन पटु स्वस्वरूपाचल स्थिति प्रशांत मूर्ति निर्दोष असुर गुरुवादि मोहन अति कारुण्य नयन उद्धवाद्व प्रवर्तक महाव्रत साधुशील साधु विप्र प्रपूजक अहिंसा यज्ञ प्रस्तोता साकार ब्रह्म वर्णन स्वामी नारायण स्वामी काल दोष निवारक सच्छास्त्र व्यसन सद्य समाधि स्थितिकारक कृष्णार्चा स्थापन कर कौलद्विडकलितारक प्रकाश रूपो निर्दंभ सर्वजीव हितावह भक्ति संपोषको वाग्मी चतुर्वर्ग फलप्रद निर्मत्सरो भक्तवर्मा बुद्धिदाता पावन अबुद्धेरद ब्रह्मधाम दर्शकश्चापराजित आसमुद्रांत सत्कीर्ति श्रित संस्कृति मोचन उदार सहजानंद साध्वी धर्म प्रवर्तक कंदर्प दर्प दलनो वैष्णव कृपुकारक पंचायतन सन्मानो नैष्टिक व्रत पोषक प्रतिज्ञो भक्तवत्सल अरोषाणो दीर्घदर्शी षडुर्मे विजयक्षम निरहंकृतिरद्रोह अर्जु सर्वोपकारक नियामकश्चोपशम स्थितिर्विनयवान गुरु अजात वैरी निर्लोभो महापुरुषात्मद समर्यादो व्यास सिद्धांत बोधक मनोनिग्रह युक्तिज्ञो यमदूत विमोचक पूर्ण काम सत्यवादी गुणग्राही गतस्मय सदाचार प्रियतर पुण्य श्रवण कीर्तन सर्वमंगल सद्रूप नाना गुण विशेषित इत्येतत्परमं स्तोत्रं जनमंगल संनितं यः पठेत् तेन पठितं भवेद् वै सर्वमंगलं यः पठेत् शृणुयात् भक्त्या त्रिकालं श्रावयेच्च वा एतत् तस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थं चतुष्टये दुर्लभं नास्ति किमपि हरि कृष्ण प्रसादतः भूत प्रेत पिशाचानां डाकिनी ब्रह्म राक्षसां योगिनीनां तथा बाल ग्रहादीनां उपद्रव अभिचारो रिपुकृतो रोगश्चान्योपद्रव अयूतावर्तनादस्य नश्यत्येवं न संशय दशावृत्त्या प्रतिदिनमस्याभीष्टं सुखं भवेत् गृहीभिश्चाज्ञिभिश्चापि पठनीयमिदं ततः इति श्री शतानंद मुनि विरचितम् अत शुद्धोदक स्नानम् ओम वरुणस्योस्तंबनमसि वरुणस्य स्कंबसर्जनिस्तो वरुणस्य ऋतसदन्यसि वरुणस्य ऋतसदनमासिद शुद्धोदक स्नानं समर्पयामि कपुडु शुद्धोदक स्नानं समर्पयामि તમે એક ચમચી જળ મૂકી દેજો ડીશમાં આચમનિયમ સમર્પયામિ નાડા છે
तस्माद्यज्ञात् सर्वहुतरुचः सामानि जग्निरे छन्दाम गोंसि जग्निरे तस्माद्यजुस्तस्मादजायत वस्त्रोपवस्त्रं समर्पयामि। एक चमची जळ મૂકી દેવું समर्पयामि। यज्ञ पवित्र जनै तस्मादश्वा अजायन्त ये केचोभयादतः गावो हजग्निरे तस्मात् अजावयः यज्ञोपवीतं समर्पयामि। एक चमची जळ મૂકી દેવું समर्पयामि। પછી આ કરી દેજો સ્વામી હરખું કરી દેજો। हाथમાં ચોખા રાખવા ભગવાનને આભૂષણ અર્પણ કરીએ છીએ। રત્નાઢ્ય રસના કિરીટ કટક અસ્ત્ર કુંડલૈશ્ચોર્મિકા મંજીરાંગદ શૃંખલાદિબિરહમ જાંબૂનદાભૂષણૈ हारैर्मौक्तिक निर्मितैश्च विविधैर गुच्छादिभिः शेखरै त्वां भक्त्यात्मज पूजयामि कृपया त्वं श्रीहरे स्वीकुरु आभूषणानि समर्पयामि। भगवान ने चंदन नो चांदलो करी जवो। तम यज्ञं बर्हिषि प्रोक्षं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये। चंदनं समर्पयामि चोखा ले रखवा। अक्षताश्च सुरश्रेष्ठ कुंकुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाण परमेश्वर अक्षतान् समर्पयामि। फूल रखवा। ओम यत्पूरुखं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासित् किं बाहु किमुरुपादा उच्येते। पुष्पाणि पुष्पमालां च समर्पयामि। હવે પૂજ્યામી આવે એટલે ચોખાના બબ્બે દાણા ચડાવજો। આ રહ્યા ચોખા। ओम वराहाय नमः पादौ पूजयामि। ओम कुर्माय नमः ओम वृषभाय नमः ओम मत्स्याय नमः ओम वामनाय नमः ओम नृसिंहाय नमः ओम नारायणाय नमः ओम बुद्धाय नमः ओम कल्किने नमः ओम कुमाराय नमः ओम रामाय नमः ओम यज्ञनारायणाय नमः ओम कपिलाय नमः ओम हरये नमः ओम कृष्णाय नमः ओम इष्टदेवाय श्री स्वामीनारायणाय नमः सर्वांगाणि। હવે નમઃ આવે એટલે ચડાવજો। ओम अवतारिणे श्री स्वामीनारायणाय नमः ओम अवतारिणे श्री स्वामीनारायणाय नमः ओम अवतारिणे श्री स्वामीनारायणाय नमः ओम श्री कृष्णाय नमः ओम वासुदेवाय नमः ओम नरनारायणाय नमः ओम प्रभवे नमः ओम भक्तिधर्मात्मजाय नमः ओम अजन्मने नमः ओम कृष्णाय नमः ओम नारायणाय नमः ओम हरये नमः ओम हरिकृष्णाय नमः ओम घनश्यामाय नमः ओम धार्मिकाय नमः ओम भक्तिनंदनाय नमः ओम बृहद्व्रतधराय नमः ओम शुद्धाय नमः ओम राधा कृष्णेष्ट दैवताय नमः ओम मरुत्सुतप्रियाय नमः ओम कालीभैरवादिति भीषणाय नमः ओम जितेन्द्रियाय नमः ओम जिताहाराय नमः ओम तीव्रवैराग्याय नमः ओम आस्तिकाय नमः ओम योगेश्वराय नमः ओम योगकला प्रवृत्तये नमः ओम अतिधैर्यवते नमः ओम ज्ञानिने नमः ओम परमहंसाय नमः ओम तीर्थकृते नमः ओम तैर्थिकार्चिताय नमः ओम क्षमानिधये नमः ओम सदोन्निद्राय नमः ओम ध्याननिष्ठाय नमः ओम तपःप्रियाय नमः ओम सिद्धेश्वराय नमः ओम स्वतंत्राय नमः ओम ब्रह्म विद्या प्रवर्तकाय नमः ओम पाषण्डोच्छेदन पटवे नमः
ओम स्वस्वरूपाचलस्थितये नमः ओम प्रशान्तमूर्तये नमः ओम निर्दोषाय नमः ओम असुरगुर्वादिमोहनाय नमः ओम अतिकारुण्यनयनाय नमः ओम उद्धवाध्वप्रवर्तकाय नमः ओम महाव्रताय नमः ओम साधुशीलाय नमः ओम साधुविप्रप्रपूजकाय नमः ओम अहिंसयज्ञप्रस्तोत्रे नमः ओम साकार ब्रह्मवर्णनाय नमः ओम स्वामिनारायणाय नमः ओम स्वामिने नमः ओम कालदोषनिवारकाय नमः ओम सच्छास्त्रव्यसनाय नमः ओम सद्य समाधिस्थितिकारकाय नमः ओम कृष्णार्चास्थापनकराय नमः ओम कौलद्विषे नमः ओम कलितारकाय नमः ओम प्रकाशरूपाय नमः ओम निर्दम्भाय नमः ओम सर्वजीवहितावहाय नमः ओम भक्तिसम्पोषकाय नमः ओम वाग्मिने नमः ओम चतुर्वर्गफलप्रदाय नमः ओम निर्मत्सराय नमः ओम भक्तवर्मणे नमः ओम बुद्धिदात्रे नमः ओम अतिपावनाय नमः ओम बुद्धिर्ते नमः ओम ब्रह्मधामदर्शकाय नमः ओम अपराजिताय नमः ओम आसमुद्रान्तसत्कीर्तये नमः ओम श्रितसंस्कृतिमोचनाय नमः ओम उदाराय नमः ओम वैष्णवाय नमः ओम साध्विधर्मप्रवर्तकाय नमः ओम कंदर्पदर्पदलनाय नमः ओम वैष्णवक्रतुकारकाय नमः ओम पंचायतनसन्मानाय नमः ओम नैष्टिकव्रतधराय नमः ओम प्रगल्भाय नमः ओम निःस्पृहाय नमः ओम सत्यप्रतिज्ञाय नमः ओम भक्तवत्सलाय नमः ओम अरोषणाय नमः ओम दीर्घदर्शिने नमः ओम षडूर्मि विजयक्षमाय नमः ओम निरहंकृतये नमः ओम अद्रोहाय नमः ओम ऋजवे नमः ओम सर्वोपकारकाय नमः ओम नियामकाय नमः ओम उपशमस्थितये नमः ओम विनयवते नमः ओम गुरवे नमः ओम अजातवैरिणे नमः ओम निर्लोभाय नमः ओम महापुरुषाय नमः ओम आत्मदाय नमः ओम अखंडितार्षमर्यादाय नमः ओम व्याससिद्धान्तबोधकाय नमः ओम मनोनिग्रहयुक्तिज्ञाय नमः ओम यमदूतविमोचकाय नमः ओम पूर्णकामाय नमः ओम सत्यवादिने नमः ओम गुणग्राहिणे नमः ओम गतस्मयाय नमः ओम सदाचारप्रियतराय नमः ओम पुण्यश्रवणकीर्तनाय नमः ओम सर्वमङ्गलसद्रूपनानागुणविचेष्टिताय नमः ओम अवतारिणे श्री स्वामिनारायणाय नमः ओम अवतारिणे श्री स्वामिनारायणाय नमः अवतारिणे श्री स्वामिनारायणाय नमः। या पूजा पर थोड़ा थोड़ा चढ़ावी दो भगवान को। अबीलम च गुलालम च चुवा चंदनमेव च नाना परिमल द्रव्यै प्रियतां परमेश्वर सौभाग्य द्रव्याणि समर्पयामि। आत्मनिमा जळ लई राखवो सुगंधी द्रव्यवासाढ्यम विष्णु तैलम मनोहरम वांछितं सर्वलोकानां भगवन् प्रतिगृह्यताम्। ब्राह्मणोस्य मुखमासीत् बाहुराजन्यः कृतः उरुतदस्य यद्वैश्यः पद्भ्यां गुंशूद्रो अजायत। चन्द्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। धूपं आग्रापयामि दीपं दर्शयामि अथ नैवेद्यम्। भगवान મૂકી દો અને કેમેરો પાછો સેટ કરી દો એ બધું। આપણે હાથમાં જો अथ नैवेद्यम् ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। नाभ्या आसीदन्तरिक्षगुं शीर्ष्णो द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकारकल्पयम्।
નૈવેદ્યમ નિવેદયામિ પૂર્વાપોષણમ સમર્પયામિ. ભગવાનને 5 વખત જમાડવા. ઓમ પ્રાણાય નમઃ, ઓમ અપાનાય નમઃ, ઓમ વ્યાનાય નમઃ, ઓમ ઉદાનાય નમઃ, ઓમ સમાનાય નમઃ. 1 ચમચી જળ મૂકી જવું. મધ્યે પાનીયમ સમર્પયામિ. ફરી જમાડવા. ઓમ પ્રાણાય નમઃ, ઓમ અપાનાય નમઃ, ઓમ વ્યાનાય નમઃ, ઓમ ઉદાનાય નમઃ, ઓમ સમાનાય નમઃ. 3 વખત જળ મૂકી જવું. ઉત્તરાપોષણમ મુખ પ્રક્ષાલનમ સમર્પયામિ. ચંદનના છાંટા નાખી જવા. કરોદ વર્તનાર્થે ચંદનમ સમર્પયામિ. આ લઈ રાખવા. યત્પુરુષેણ હવિખા દેવા યજ્ઞમતન્વત વસંતો સ્યાસિદાજમ ગ્રીષ્મ ઇદ્મઃ શરદ્દવિ મુખવાસમ સમર્પયામિ. લઈ લો. ફલાર્ઘ્યમ 1 ચમચીમાં જળ લઈ રાખજો. ઇદમ ફલમ મયા દેવ સ્થાપિતમ પુરતસ્તવ તેન મે સફલાવાપ્તિર્ભવે જન્મનિ જન્મની. ફલાર્ઘ્યમ સમર્પયામિ. ચોખા લઈ રાખવા. હિરણ્ય ગર્ભ ગર્ભસ્થમ હેમ બીજમ વિભાવસો અનંત પુણ્ય ફલદ મત શાંતિમ પ્રયચ્છ મે દક્ષિણામ સમર્પયામિ. અથ નિરાજનમ. સહજાનંદ સ્વામી મહારાજની જય. જય સદગુરુ સ્વામી પ્રભુ જય સદગુરુ સ્વામી. સહજાનંદ દયાળુ સહજાનંદ દયાળુ બળવંત નામી ચરણ સરોજ તમારા વંદો કર જોડે પ્રભુ વંદો કર જોડે. ચરણે શેષ ધર્યાથી ચરણે શેષ ધર્યાથી દુઃખ નાખ્યા તોડી નારાયણ નર ભ્રાતા દ્વિજ કુળ તનુધારી પ્રભુ દ્વિજ કુળ તનુધારી. પામર પતિત ઉધાર્યા પામર પતિત ઉધાર્યા. અગણિત નર નારી નિત્ય નિત્ય નૌતમ લીલા કરતાય વિનાશી પ્રભુ કરતાય વિનાશી. 68 તીરથ ચરણે 68 તીરથ ચરણે કોટી ગયા કાશી પુરુષોત્તમ પ્રગટનું જે દર્શન કરશે પ્રભુ જે દર્શન કરશે. કાળ કર્મથી છૂટી કાળ કર્મથી છૂટી કુટુંબ સહિત તરસે આયવસર કરુણા નિધિ કરુણા બહુ કીધી વાલે કરુણા બહુ કીધી. મુક્તાનંદ કહે મુક્તિ મુક્તાનંદ કહે મુક્તિ સુગમ કરી દીધી પ્રભુ જય સદગુરુ સ્વામી. જળથી પ્રદક્ષિણા કરી દેવી. જલે ન પ્રદક્ષિણી કૃત્ય. ફૂલ લઈ અને આરતી આપી દેવી. નિરાજનમ સમર્પયામી. દેવાભિવંદનમ દેવાભિવંદનમ આત્માભિવંદનમ. હાથ ધોઈ નાખવા. પ્રદક્ષિણા કરીએ છીએ એવી ભાવના કરી હાથ જોડી રાખવા. સપ્તાસ્યાસન પરિદય સ્ત્રી સપ્ત સમિદઃ કૃતઃ દેવાયજ્ઞમ તનવાના અભગ્નન પુરુષમ પશુમ પ્રદક્ષિણામ સમર્પયામિ. નમસ્કાર કરવા. નમઃ સર્વહિતાર્થાય જગદાધાર હેતવે
साष्टांगोऽयं प्रणामस्ते प्रयत्नेन मया कृतः नमस्कारान् समर्पयामि अथ मंत्र पुष्पांजलि। खोबोदरी राखो। ओम यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ओम राजाधिराजाय प्रसय कल्याणकारिणे नमो नारायणाय पावितात्मीय जनाय श्रीवासुदेवाय स्वाश्रितानंत जन्म पापग्ने वयं वै नमस्कुर्महे कृष्णाय भूयो हरिकृष्णाय नीलकंठाय नमो नमः। सत्वं कामान् कामकामाय मह्यं कामेश्वरः पुष्यपुत्रो ददातु देवाधिदेवाय वै श्रवण संपत्प्रदात्रे महाराजाय नमः। देहि साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ट्यं राज्यात् अधिकं महाराज महाधिपत्यं त्वदीयं मे दास्यं समुद्रपर्यन्तायाः सार्वभौमश्रियः आद्विपरार्धायुर्विधिपदाप्तैरपि अधिकमेकराडाख्यं सत्यमेव त्वदाधिपत्यं मन्ये ब्रह्माण्डाधीशः त्वदाप्तेश्वर्यात् तस्मात् नान्यत्वत्तः कामयामहे। भगवते श्री स्वामिनारायणाय नमः। मंत्र पुष्पांजलिं समर्पयामि। अथ अष्टराजोपचारः समर्पयामि। आवे तो बे दाणा चढ़ावजो चोखाना। छत्रं समर्पयामि चामरं समर्पयामि दर्पणं समर्पयामि व्यंजनं समर्पयामि सूर्यमुखीं समर्पयामि नृत्यं समर्पयामि गीतं समर्पयामि वाद्यं समर्पयामि। आत्मनिमा जळ लई राखवो। अष्टराजोपचारान् समर्पयामि। बे हाथ जोड़ी प्रार्थना करवी। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव। भव संभव भीति वेदनं सुख संपत् करुणानिकेतनं व्रतदान तपक्रिया फलम सहजानंद गुरुं भजे सदा मय चारुलोचनम शरणायात जनार्ति मोचनम पतितोद्धरणाय तत्परम सहजानंद गुरुं भजे सदा। प्रार्थना पूर्वक नमस्कारं समर्पयामि। હવે બે હાથ જોડી અને ભગવાનને ક્ષમા માંગવાની કે હે મહારાજ અમારી પૂજા અંગીકાર કરવા માટે આપ પધાર્યા। કોઈ વસ્તુ લાવવામાં મારાથી બોલવામાં તમારાથી સાંભળવામાં ચઢાવવામાં ક્યાંય કોઈ પણ પ્રકારની ભૂલ થઈ હોય તો આપ અમને ક્ષમા કરજો। અમે આપના સંતાન છીએ, અમારી ઉપર રાજી રહેજો અને આ મહાપૂજાને આપ અંગીકાર કરજો। मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे। जानामि न जानामि तवार्चनं पूजां चैव न जानामि परमेश्वर अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा परमेश्वर भगवते श्री स्वामी नारायणाय नमः क्षमापणं समर्पयामि। अथ अर्पणम्। चमचीમાં જળ લઈ રાખવાનું, ચોખાના બે દાણા મૂકવાના। આપણે મહાપૂજા કરી એ મહાપૂજાનું ફળ આપણે ભગવાનના ચરણારવિંદમાં અર્પણ કરીએ છીએ। ભગવાનને પ્રાર્થના કરીએ છીએ, હે મહારાજ આ મહાપૂજાનું ફળ જે યજમાનના નિમિત્તે કરી છે, યજમાનનું કલ્યાણ થાવ, પરિવારમાં સુખ શાંતિ રહે, તમામ જીવોને સુખ શાંતિ રહે, અમારા જીવનમાં પણ સુખ શાંતિ રહે, એવા હેતુથી આ મહાપૂજા આપના ચરણમાં અર્પણ કરીએ છીએ। ओम भारत वर्षे आर्यावर्तांतर्गत ब्रह्मावर्तैक देशे गुजरात प्रांते अत्र आदिनारायण संवत्सरे नारायणायने शरद ऋतौ महामांगल्य फलप्रद मासोत्तम मासे आसो मासे कृष्ण पक्षे द्वितीयायां तिथौ सोमवासरे बोलो मम यजमानस्य सकल मनोरथ सिद्ध्यर्थे अनेन यथा ज्ञानेन यथा शक्ति कृतेन श्री महापूजा कर्मणा परमात्मा श्री नारायण
सांगः सपरिवारः प्रियतां न मम। फरी चमचीमां जल लई राखजो। कृतेस्मिन् श्री महापूजाख्ये कर्मणि न्यूनातिरिक्तं यत् कर्म तत्सर्व श्रीमन्नारायण प्रसादात् परिपूर्णमस्तु। अथ विसर्जनम। भगवान ने प्रार्थना करिए कि हे महाराज, अमे महापूजा माटे आपनु आवाहन करेलू, तमाम देवताओने ऋषिओने अवतारोने लई आप पधार्या, अमारी पूजा अहींया पूर्ण थाय छे, एटले आप दिव्य सिंहासन में विराजमान थाओ, अमारा हृदयनी अंदर विराजमान थाओ। ज्यारे पण याद करिए त्यारे अमारी पूजाने अंगीकार करवा माटे पुनः पधारजो। श्रद्धा पूर्वमनेन चारु विधिना शश्वन महापूजनम स्वस्तेवाचरते स्वधर्मरतये भक्ताय सर्वात्मना दिव्यं भूरित दीप्सितं प्रददतं सर्वोत्तमं सत्सुखं त्वामात्मेश विसर्जयामि हृदिमे सर्वांगदेवैः सह स्वस्थानं गच्छ देवेश पूजामादाय माम किम् इष्टकाम प्रसिद्ध्यर्थं पुनरागमनाय च। હવે પેલામાંથી 3 ચમચી જળ લઈને સૂંઘી જવાનું છે, સૂંઘીને મૂકી દેવાનું। ओम श्री नारायणाय नमः, ओम श्री नारायणाय नमः, ओम श्री विष्णुवाय नमः, ओम श्री विष्णवे नमः। हाथ धोई नाखवाना। ओम विघ्न होत सब नाश मगन हो वो हरिगुण गावे, पाप पुंज सब टरत बहोरी भव में नहीं आवे। धन धान्य पुत्र संपत्ति बड़े कृष्ण चरण रति पावहे, मुनि मुक्त कहे सो भक्त के संकट निकट न आवहे। पंचामृत नो प्रसाद आपजो, हाथ में लई रखजो। अकाल मृत्यु हरणम सर्व व्याधि विनाशनम हरिपादोदकम तीर्थम जठरे धारयाम्यहम। पादोदकम धर्मपुत्रम पिबति यो नरस्तव तस्यांतर्गतजं पापम नश्यति नात्र संशयः। लाडू चालશે, लाडू। नारायण प्रसादम तु गृहीत्वा भक्ति भावतः सर्वान् कामान् वाप्नोति प्रेत्य सायुज्यमाप्नुयात्। सहजानंद स्वामी महाराजनी जय। श्रीपतिं श्रीधरं सर्वदेवेश्वरं भक्तिधर्मात्मजं वासुदेवं हरे माधवं केशवं कामदं कारणं स्वामिनारायणं नीलकण्ठं भजे। स्वं नारायण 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 नारायण। सहजानंद स्वामी महाराजनी जय। लक्ष्मी नारायण देवनी जय। श्री कृष्ण बलदेव रेवती मात की। श्री धर्म भक्ति वासुदेवनी जय। श्री विघ्न नायक देवनी जय। श्री कष्ट भंजन देवनी जय। श्री सदगुरु देवनी जय। श्री 500 परमहंसनी जय। श्री भारत मात की जय। जय स्वामीनारायण। फिनिश करो પછી શેર કરો।